श्रीगुरुभ्यो नमः। गीशाद्यासु मनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। प्रथमाध्यायस्य चतुर्थे पादे सप्तमम् अधिकरणम् आग्नेयाधिकरणम्। अस्मिन् पादे द्वितीयाधिकरणम् आरभ्य षष्ठाधिकरणपर्यन्तं चतुर्भिः निमित्तैः कर्मनामधेयत्वं व्यवस्थापितम्। अधुना अस्मिन् अधिकरणे तदपवादः उच्यते। अतः पूर्वाधिकरणैः सह अस्य अधिकरणस्य आपवादिकी संगतिः वर्तते। यदाज्ञेयोष्टाकपालः इति नाम गुणोऽथवा नामाग्निहोत्रवत् मैवं नामत्वे देवता नहि मंत्रोऽपि नेह प्रत्यक्षः तद्धितात् देवता विधिः देवद्रव्य विशिष्टस्य विधानादेकवाक्यता। दर्शपूर्णमासयोः श्रूयते। किं श्रूयते? यदाग्नेयः अष्टाकपालः अमावास्यायां पौर्णमास्यां च अच्युतो भवति इति। तत्र यथा अग्निहोत्र शब्दः अग्नये होत्रम् अत्र इति अमुम् अर्थं निमित्तीकृत्य कर्मनामधेयम् अंगीकृतं, तथा आग्नेय शब्दः अग्निसंबन्धं निमित्तीकृत्य कर्म नाम स्यात्। पूर्वपक्षः एवं वर्तते। आग्नेयः इति अधुना लोके आग्नेययागः इत्येव व्यवहारः क्रियते। अर्थात् आग्नेय शब्दः कर्म नामधेयम् इति स्वीकृत्य व्यवहारः क्रियते। वस्तुगत्या आग्नेय शब्दः कर्म नामधेयं नास्ति, देवता बोधकं तत्। सोमयागः इति व्यवहारः क्रियते किल, तत्र सोमपदं कर्म नामधेयं नास्ति। सोमपदं द्रव्य विशिष्ट यागं बोधयति। अर्थात् सोमद्रव्यवान् यः यागः तं बोधयति। अतएव तत्र मत्वर्थलक्षण अस्माभिः सिद्धान्तिभिः एव अंगीक्रियते। इदं किमर्थम् उक्तं पश्यन्तु। तस्य यागस्य ज्योतिष्टोमः इति संज्ञा वर्तते यद्यपि, तथापि सोमयागः इति व्यवहारोऽपि लोके दृश्यते। तावता सोमेन यजेत इत्यत्र सोम इति पदं कर्मनामधेयमिति न अंगीक्रियते। केवलं तथा व्यवहारः वर्तते तावदेव। यदि सोमपदं कर्मनामधेयं तर्हि तत्र मत्वर्थलक्षणायाः आवश्यकता एव न भवेत्। परन्तु अस्माभिः असकृत् ग्रन्थे सोमेन यजेत इत्यत्र मत्वर्थलक्षणा वर्तते। कुतः? सोमवान् यागः इत्यर्थः अपेक्षितः अस्ति सोमपदस्यैव। मत्वर्थलक्षणां विना तादृश अर्थः न सिद्ध्यति। अतः सोमपदे मत्वर्थलक्षणा इति बहुत्र अस्माभिः पठितम्। अनेन किम् अवगम्यते इत्युक्ते, लोके व्यवहारं दृष्ट्वा लोकव्यवहारानुसारेण किंचित् पदं यागनामधेयम् इति निर्णेतुं न शक्यते। निर्णयितुम् अयं विषयः सम्यक् गृहीतः वा? अस्माभिरपि असकृदुच्यते किल। दर्शपूर्णमासयोः षड्यागाः वर्तन्ते, आग्नेयः इति गण्यते।
परन्तु तत्र आग्नेयशब्दः कर्मनामधेयं नास्ति इति अस्मिन् अधिकरणे तन्निरूप्यते। पश्यन्तु, यदाज्ञेयः इति शब्दः अत्र विषयः। सः शब्दः अस्मिन् पादे विषयः कः अस्ति? नामधेयनिरूपणं, पदविचारः। पूर्वं वाक्यविचारः आसीत्, अधुना तु पदविचारः। अत एव यदाज्ञेय इत्यत्र आज्ञेयशब्दः गृहीतः। सः आज्ञेयशब्दः अग्निहोत्रशब्दवत् कर्मनामधेयम् इति पूर्वपक्षी कथयति। नास्ति इति सिद्धान्तः। सः किं वदति? यथा अग्निहोत्रशब्दः अग्नये होत्रम् अत्र इति अमुमर्थं निमित्तीकृत्य, अर्थात् अग्नये होत्रम् इत्यत्र अग्निः देवता इति गम्यते। तथा च तादृश प्रवृत्तिनिमित्तम् आदाय, अर्थात् एकस्य नामधेयस्य किञ्चित् कारणं भवति किल। अग्निहोत्रम् इति कर्मणः नाम इति अङ्गीकृतं, तत्र किं कारणम् इति पृच्छामश्चेत् झटिति किम् उत्तरं भवेत्? अग्नये होत्रम् अस्मिन् कर्मणि इति भवेत् किल। तदेव प्रवृत्तिनिमित्तम् इति उच्यते। तत्र कारणम् इति सामान्यभाषया वक्तुं शक्यते। नाम्नः किं निमित्तम् इति प्रश्नः भवति, तर्हि तत्र उत्तरम् एतादृशं भवति। तदेव निमित्तं, प्रवृत्तिनिमित्तं, कारणम् इत्यादि शब्दैः व्यवह्रियते। तद्वत् प्रकृतस्थले अपि आग्नेयः इत्यत्र आग्नेयशब्दः कर्मनामधेयम्। कुतः? अस्मिन् कर्मणि देवता अग्निः वर्तते। अग्नये इदम् आग्नेयम्, अग्नये होत्रम् आग्नेयम् इति भवतु। अग्निहोत्रशब्दस्य यथा व्युत्पत्तिः भवता प्रदर्शिता, तद्वदेव अत्रापि अस्तु इति कथयति। तत्र यथा अग्निहोत्रशब्दः अग्नये होत्रम् अत्र अस्मिन् कर्मणि इत्यमुमर्थं निमित्तीकृत्य कर्म नामधेयम् इति उक्तम् अग्निहोत्रशब्दः, तथा तथैव आग्नेयशब्दः अपि अग्निसम्बन्धं निमित्तीकृत्य, अर्थात् अत्र अग्निसम्बन्धः कः इत्युक्ते अस्मिन् कर्मणि देवता उद्देश्यं किं भवति इत्युक्ते अग्निः, अतः अग्निसम्बन्धः वर्तते। तादृश अग्निसम्बन्धं निमित्तीकृत्य कर्मनाम अर्थात् आग्नेयशब्दः कर्मनाम स्यात् इति पूर्वपक्षः गृहीतः किल। इतः परं सिद्धान्तः पश्यन्तु, पूर्वेषु चतुर्षु अधिकरणेषु कर्मनामधेयत्वं व्यवस्थापितम्। अत्र तु पूर्वपक्षी कर्मनामधेयत्वम् अङ्गीकरोति आग्नेयशब्दस्य, सिद्धान्ते तु तद् न इति कथ्यते। पश्यन्तु, नामत्वे देवताराहित्यप्रसङ्गात् यदि आग्नेयशब्दः कर्मनामधेयं तर्हि तस्मिन् कर्मणि देवता प्रापक प्रमाणं न स्यात्। तर्हि अग्निहोत्र शब्दस्य कर्मनामधेयत्वम् अङ्गीकृतं, तत्रापि तादृश क्लेशः नास्ति वा इति चेत् नास्ति। कुतः? पश्यन्तु, अग्निहोत्र शब्दः देवता प्रापकः नास्ति चेदपि तत्र देवता प्राप्तिः अन्येन प्रमाणेन भवितुमर्हति। केन प्रमाणेन? अर्थात् केन शास्त्रेण? मन्त्रेण देवता प्राप्तिः भवितुमर्हति। तद्वत् अत्र आग्नेय इति शब्दः यदि कर्मनामधेयं तर्हि अस्मिन् कर्मणि देवता प्रापकं शास्त्रं किमपि अन्यत् नास्ति। अतः विषमः दृष्टान्तः वर्तते। पश्यन्तु, नामत्वे आग्नेयशब्दस्य नामत्वे देवताराहित्य प्रसंगात् अस्मिन् कर्मणि देवता प्रापक प्रमाणं न स्यात्। अग्निहोत्रे तु अग्निर्ज्योतिर्ज्योतिरग्निस्वाहा इति सायञ्जुहोति इत्यनेन वचनेन मन्त्रः प्रत्यक्षविहितः इति
मान्त्रवर्णिकी देवता लभ्यते तस्मिन्नेव प्रकरणे अयं मन्त्रः पठितः प्रकरणात् तदङ्गत्वम् अवगम्यते मन्त्रस्य तर्हि अवगत अंगत्वस्य मंत्रस्य देवता प्रापकत्वं कल्पयितुं शक्यते देवता बोधकत्वं कल्पयितुं शक्यते इति मान्त्रवर्णिकी देवता लभ्यते इह तु न तादृशः मन्त्रः अस्ति आज्ञेय शब्दस्तु देवतां विधातुं शक्नोति अर्थः गृहीतः वा अग्निहोत्रस्थले मंत्रः कश्चन वर्तते तद्वशात् देवता प्राप्तिर्भवति अत्र तु मंत्र प्राप्तिरेव नास्ति आज्ञेय शब्दं विना अतः आज्ञेय शब्दः देवतामेव प्रापयति बोधयति इत्यर्थः विधत्ते अग्निः देवता अस्य इत्यस्मिन्नर्थे तद्धितस्य उत्पन्नत्वात् अग्निशब्दोत्तरम् अकारोत्तरं दीर्घः वर्तते किल आ इति तद्धित प्रत्यय वशादेव तथा भवति तर्हि आ इति तत्र वृद्धिः भवति अकारस्य आकारः तत् किन्निमित्तम् आगतः अयं दीर्घः आकारः इत्युक्ते तद्धित प्रत्यय वशात् तर्हि तद्धित प्रत्यय वशादेव अग्निः अत्र देवता इति अवगम्यते तदेव बोधयति अग्निः देवता अस्य कर्मणः इत्यस्मिन्नर्थे तद्धितस्य प्रत्ययस्य उत्पन्नत्वात् सास्य देवता इति सूत्रम् न च एतावता आग्नेय शब्दः देवता बोधकः देवता विधायकः शब्दः इति निरूपितम् एतदुपरि प्रश्नः यदि अत्र अग्निदेवता विधीयते तर्हि न केवलं देवता विधीयते पुरोडाशद्रव्यं विधीयते कालः विधीयते इत्येवं रूपेण अनेक विधान प्रयुक्त वाक्यभेदः स्यात् इति आपत्तिः पूर्वपक्षिणा प्रदर्श्यते तस्य उत्तरं न च एवं न प्रष्टव्यं पूर्वपक्षिणा त्वया किमिति द्रव्यदेवतयोः उभयोः गुणविधानात् वाक्यभेदः इति न च शङ्कनीयम् एवं न प्रश्नः प्रष्टव्यः कुतः कर्मणः अप्राप्तत्वेन गुणद्वय विशिष्टस्य कर्मणः एकेन वाक्येन विधानात् न वाक्यभेदः अप्राप्ते तु विधीयन्ते बहवोऽपि एकयत्नतः इति किल नियमः उक्तः अत्र कर्म तु न प्राप्तं पूर्वं तर्हि अप्राप्तकर्मणः विधानं विशिष्टरूपेणापि शक्यते तदेव अत्र उक्तं कर्मणः अप्राप्तत्वेन गुणद्वय विशिष्टस्य कर्मणः एकेन वाक्येन विधानात् तस्मात् आज्ञेय शब्देन देवता देवता गुणः देवताख्य गुणः विधीयते न तु कर्मनामधेयमिदम् इति एतावता अधिकरणं निरूपितम् श्लोकः पठ्यते यदाज्ञेयः अष्टाकपालः इति नाम अथवा गुणः इति संशयः प्रदर्श्यते तत्र पूर्वपक्षः उच्यते नाम किमिव अग्निहोत्रवत् एतावता पूर्वपक्षः मैवं नामत्वे देवता न हि देवतायाः प्राप्तिरेव न भवति इति सिद्धान्तः कुतः अग्निहोत्रशब्दे भवता किं नामधेयत्वम् अङ्गीकृतम् अत्र किमर्थं न अङ्गीक्रियते इति चेत् मन्त्रोऽपि न इह प्रत्यक्षः तत्र तु प्रत्यक्षः अग्निहोत्रस्थले अत्र तु कोऽपि मन्त्रः नास्ति मन्त्रोऽपि न इह प्रत्यक्षः तर्हि अत्र देवता प्राप्तिः कथं विधानं कथम् इत्युक्ते तद्धित प्रत्ययेन तद्वदति तद्धितात् देवता विधिः तर्हि वाक्यभेद प्रसंगः अत्र भवति किल अनेक विधानात् इति चेत् तन्न भवति कुतः देव द्रव्य विशिष्टस्य विधानात् एकवाक्यता न तु वाक्यभेदः इत्यर्थः एकवाक्यता इत्युक्ते अर्थवाद विध्यर्थवादयोः उभयोः एकवाक्यता तादृश एकवाक्यता इति उच्यते
अनेकविधानं नास्ति, विद्यावृत्तिर्वा नास्ति, एकवाक्यता अस्ति इत्यर्थः। श्लोकस्य अर्थः गृहीतः किल? अत्रैव गुरुमतम् उच्यते। अत्र गुरुमतम् आह यदाज्ञेय इति प्रोक्तं न मानं विध्यसंभवात् इति चेत् न विशिष्टार्थविधौ सति अप्रमा कुतः। यदाज्ञेय इति प्रोक्तं न मानं, यदाज्ञेय इति वाक्ये आज्ञेय शब्दः न प्रमाणं, कुतः? किमपि न विधत्ते इति कृत्वा विध्यसंभवात् इति पर्यन्तं पूर्वपक्ष इति चेत् न इति सिद्धान्तः आरभ्यते। तत्र विधानम् अनेन शब्देन भवितुमर्हति। कस्य विधानं? विशिष्टस्य विधानं, विशिष्टस्य कर्मणः विधानं। तर्हि विशिष्टकर्मणः विधानं क्रियते इति कृत्वा अस्य शब्दस्य कथम् अप्रामाण्यम्? अज्ञातार्थबोधकत्वं वर्तते एव। तन्मनसि निधाय पृच्छति सिद्धान्ती विशिष्टार्थविधौ सति, अर्थात् विशिष्ट अर्थस्य कर्मणः विधानं क्रियते इति कृत्वा कुतः अप्रमा? कस्मात् अप्रामाण्यं भवति? नैव भवति इत्यर्थः। पश्यन्तु, उदाहृतवाक्ये देवताराहित्य प्रसंगेन नामत्व अभावात् गुणयोः विधौ। पश्यन्तु, देवताराहित्य अर्थात् एभिः कथम् उच्यते इति पश्यन्तु। सिद्धान्ते या युक्तिः प्रथमतया उक्ता तामेव पूर्वपक्ष अनुकूलतया गृहीता वर्तते, सा एव युक्तिः गृहीता वर्तते। सिद्धान्ते अर्थात् भाट्टमतानुसारेण सिद्धान्ते का युक्तिः उक्ता? आज्ञेय शब्दस्य कर्मनामधेयत्वे कर्मणि देवताराहित्यं स्यात् इति उक्तं किल? तामेव युक्तिं स्वीकृत्य किं वदति? उदाहृतवाक्ये देवताराहित्य प्रसंगेन कर्मनामधेयत्वे देवतायाः अभावः स्यात् इति कृत्वा नामत्वं न सिद्ध्यति। तर्हि द्रव्यं विधीयते, देवता द्रव्यं विधीयते इति स्वीक्रियते चेत् वाक्यभेदः स्यात्। तर्हि उभयथापि अस्य शब्दस्य वैयर्थ्यम् अप्रामाण्यम् इति कथयति। पश्यन्तु, अस्य शब्दस्य आज्ञेय शब्दस्य प्रामाण्यं कथं वक्तुं शक्यते? नामधेयत्वे अस्य प्रामाण्यं सिद्ध्यति। कर्मनामधेयं चेत् विधेय याग परिच्छेदकत्वेन अस्य शब्दस्य प्रामाण्यं सिद्ध्यति। अथवा द्रव्यं देवतां वा विधत्ते चेत् तदानीं विधायकत्वेन प्रामाण्यं सिद्ध्यति अस्य शब्दस्य। नामधेयत्वं तु अस्य शब्दस्य नास्ति इति सिद्धान्तिना एव उक्तम्। कुतः? अस्य आज्ञेय शब्दस्य नामधेयत्वे कर्मणि देवतायाः प्राप्तिर्न स्यात्। तर्हि अस्य आज्ञेय शब्दस्य कर्म नामधेयत्वेन प्रामाण्यं वक्तुं न शक्यते। कर्म परिच्छेदकत्वेन प्रामाण्यं वक्तुं न शक्यते। परन्तु सिद्धान्तिना किम् अङ्गीकृतं? देवता विधायकत्वेन प्रामाण्यम् अङ्गीकृतं। तदपि न संभवति इति पूर्वपक्षी कथयति। कुतः इत्युक्ते अनेकविधान प्रयुक्त वाक्यभेदः भवेत्। तदानीं गुणविधायकत्वे देवताविधायकत्वे वाक्यभेददोषः भवेत्। तथा च नामधेयत्वेनापि प्रामाण्यं नास्ति, देवताविधायकत्वेन गुणविधायकत्वेन च प्रामाण्यं नास्ति इति पूर्वपक्षी कथयति। उदाहृतवाक्ये देवताराहित्य प्रसंगेन नामत्व अभावात् गुणयोः विधौ वाक्यभेदाच्च विद्यसंभवात् अप्रामाण्यम् इति पूर्वपक्षः। तदानीं सिद्धान्ती कथयति, यद्यपि कर्मनामधेयत्वं नास्ति इति कृत्वा
विधाय विधेय याग परिच्छेदकत्वेन प्रामाण्यं न सिद्ध्यति। कस्य शब्दस्य? आग्नेय शब्दस्य। अथापि देवता विधायकत्वेन अस्ति प्रामाण्यम्। तर्हि वाक्यभेददोषः अस्ति इत्युक्तम् इति चेत् न। विशिष्टस्य एकस्य विधानात् गुणद्वय विशिष्ट कर्म विधि संभवात् प्रामाण्यम् इति सिद्धान्तः। एतावता इदम् अधिकरणं समाप्यते। अग्रिमम् अधिकरणम् अथ अष्टमं बर्हिराज्याधिकरणम्। सापवादे कर्म नाम विचारे समाप्ते प्रसंगात् बर्हिराज्यादि द्रव्य नाम विचारः क्रियते इति प्रासंगिकी संगतिः। पश्यन्तु, पूर्वाधिकरण पर्यन्तं नामधेय विचारः कृतः, अर्थात् षट्सु अधिकरणेषु कर्म नामधेयत्वं निरूपितम्। अन्तिमे सप्तमे अधिकरणे तद् अपवादः निरूपितः। अधुना नामधेय शब्दानां विषये विचारः न क्रियते, किन्तु केचन शब्दाः वर्तन्ते। बर्हि शब्दः, आज्य शब्दः, एतादृश प्रोक्षणी शब्दः, एतादृश शब्दानाम् अर्थः कः इति विचारः क्रियते। कुतः? अयं पादः पदविचारात्मकः वर्तते इति आरम्भे एव उक्तम्। अस्मिन् पादे पदानां विषये विचारः क्रियते इति। अतः अत्र नामधेयातिरिक्त शब्दाः केचन वर्तन्ते किल, तेषां विषये विचारः क्रियते इति कृत्वा प्रासंगिकी संगतिः वर्तते। अर्थात् शब्द विषयक प्रचार विचारः क्रियते इत्यतः प्रसंगात् अन्येषां शब्दानां विषये विचारः क्रियते इत्यर्थः। तस्मात् प्रासंगिकी संगतिः वर्तते। अथ अष्टमाधिकरणम् आरचयति। बर्हिराज्य पुरोडाश शब्दाः संस्कारवाचिनः जात्यर्था वा शास्त्ररूढेः ते स्युः संस्कारवाचिनः जातिं त्यक्त्वा न संस्कारे प्रयुक्ता लोकवेदयोः विनापि संस्कृतिं लोके दृष्टत्वात् जातिवाचिनः। दर्शपूर्णमासयोः श्रूयते किं बर्हिर्लुनाति आज्यं विलापयति पुरोडाशं पर्यग्निकरोति इति। अत्र बर्हिरादि शब्दानां शास्त्रे सर्वत्र संस्कृतेषु तृणादिषु प्रयोगात् पील्वादि शब्देषु शास्त्रीय रूढि प्राबल्यस्य उक्तत्वात् यूप आहवनीयादि शब्दवत् संस्कारवाचिनः बर्हिरादि शब्दाः। पश्यन्तु, अस्मिन् अधिकरणे बर्हिर्लुनाति इत्यादि वाक्यानि विषयः। तत्र बर्हिरादि शब्दानाम् अर्थः कः? मीमांसा शास्त्रानुसारेण जातौ शक्तिः इति पूर्वं पठितं वर्तते। तदादाय यदि आलोचना क्रियते तर्हि बर्हिः शब्दस्य बर्हिषि विद्यमानः यः धर्मः जातिर्वा सः अर्थः भवेत्। आज्यत्वं बर्हिष्ठम् इत्यादि अर्थः भवेत्। अत्रैव संशयः। अत्र आज्यादि शब्दानाम् आज्यत्वम् अर्थः वा अथवा यागे आज्यम् इति शब्दः प्रयुज्यते किल, कीदृश आज्ये एतादृश शब्दप्रयोगः क्रियते इत्युक्ते उत्पवनादि संस्कार संस्कृत आज्ये एव। अर्थः गृहीतः वा? लोके लोके आज्यम् इति शब्दः व्यवह्रियते, उपयुज्यते किल, सः शब्दः कस्मिन् अर्थे उच्यते? आज्यत्व विशिष्ट
पदार्थः यः अस्ति स एव आज्यशब्दस्य अर्थः लोके, तथैव किल अस्ति? अयं विषयः अवगतः न वा? अवगतः। कर्मसु यागे आज्यशब्दस्य किं व्यवहारः कस्मिन् अर्थे क्रियते? आज्यशब्दस्य प्रयोगः केवल आज्यत्व विशिष्ट आज्ये वा अथवा उत्पवनादि संस्कृत आज्ये वा? संस्कृत आज्ये। संस्कृत आज्ये किल? तर्हि पश्यन्तु, अस्माभिः किं पठितं? विशेषणे शक्तिः इत्येव किल अर्थः गृहीतः, नियमः कृतः। विशेषणे जातौ शक्तिः इति उक्तम्, अथापि विशेषणे शक्तिः इत्यत्रैव पर्यवसानम् इत्यपि उक्तम्। तदादाय चिन्तयामश्चेत् अधुना पश्यन्तु, आज्यम् आज्ये संस्कारः वर्तते, संस्कार विशिष्टं भवति आज्यं चेत् संस्कारः विशेषणं भवति। सम्यक् अस्ति वा? तर्हि पश्यन्तु, आज्यत्व विशिष्टम् आज्यं लोके, कर्मसु संस्कार विशिष्टम् आज्यम्। इदं किमर्थं मया उक्तम्? उभयत्र पश्यन्तु, विशेषणम् अन्यदन्यद् अस्ति। लोके आज्यत्वं विशेषणम्, अत्र तु संस्कारः विशेषणं। तर्हि आज्यशब्दस्य विशेषणे शक्तिः इति चेत् आज्यशब्दस्य अर्थः संस्कारः इति वक्तव्यः वा आज्यत्वम् अर्थः इति वा वक्तव्यं? किम् इति प्रश्नः। प्रश्नः सम्यक् गृहीतः वा? गृहीतः। तदानीं पूर्वपक्षी किं कथयति? संस्कारः एव आज्यशब्दस्य अर्थः, न तु आज्यत्वं धर्मः। कुतः एवम् इति चेत् लोके व्यवहारः यथा कथञ्चित् भवति, अत्र यागे ये वर्तन्ते प्रवर्तन्ते तेषां व्यवहारः एव ग्राह्यः। कुतः तथा इति चेत् सः पूर्वपक्षी कथयति, भवता एव एतादृश सिद्धान्तः उक्तः। कुत्र उक्तः? एवं किञ्चित् स्मरन्तु। तृतीयपादे पञ्चमाधिकरणे यववराहाधिकरणे वार्तिकमतानुसारेण वर्णकान्तरं किञ्चित् उक्तम्। पीडुशब्दस्य अर्थः हस्ति गजः वा इत्युक्ते म्लेच्छप्रसिद्धिमादाय अथवा आर्यप्रसिद्धिमादाय पीडुशब्दस्य अर्थः वृक्षः इति वा इति प्रश्नः पृष्टः। तदानीं कः सिद्धान्तः उक्तः? आर्यप्रसिद्धिमादाय पीलुशब्दस्य वृक्षः एवं, पीलुशब्दस्य वृक्षः एव अर्थः ग्राह्यः इति उक्तं। तत्र युक्तिः का उक्ता इत्युक्ते लौकिकव्यवहारे सर्वत्र किं समता यद्यपि भवति, अथापि वैदिकव्यवहारे आर्याणामेव प्रसिद्धिः ग्राह्या। कुतः? तैरेव संव्यवहारः क्रियते। शब्द तदर्थयोः ग्रहणं समीचीनं शास्त्रोक्तं तेषामेव भवति इति युक्तिः प्रदर्शिता। स्मर्यते किल? तदादाय अधुना पूर्वपक्षी किं कथयति? आज्यत्वविशिष्टम् आज्यं लोके शब्दार्थत्वेन गृह्यते, अस्तु, परन्तु वैदिकैः कुत्र व्यवहारः क्रियते? आज्यशब्दस्य प्रयोगः क्रियते इत्युक्ते संस्कारविशिष्टे एव, अतः तदेव ग्राह्यम्। अर्थात् आज्यशब्दस्य संस्कारः अर्थः, बर्हिशब्दस्य संस्कारः एव अर्थः इति कथयति पूर्वपक्षी। सम्यक् पूर्वपक्षः गृहीतः वा अधुना? गृहीतः। अहं पङ्क्तिं पठामि, उक्तम् अर्थं स्मृत्वा पङ्क्तिं पश्यन्तु, क्वचित् संशयः अस्ति पृच्छन्तु। अत्र बर्हिरादिशब्दानां शास्त्रे सर्वत्र संस्कृतेषु तृणादिषु प्रयोगात्, बर्हि शब्दमादाय विचारः क्रियते इति कृत्वा संस्कृतेष्वेव तृणादिषु प्रयोगात् वेदकरणं
वेदकरणं क्रियते किल, वेदः इत्युक्ते दर्भमुष्टिः सम्पाद्यते, तदानीं वा अथवा बर्हिर्लवणकाले मन्त्रेण तद् उच्चार्य किल कर्तनं क्रियते, लवणं क्रियते, एवं रूपेण सर्वत्र संस्कारः किञ्चित् भवति तत्र। तर्हि तादृश संस्कार विशिष्टे एव तृणे बर्हि शब्दस्य प्रयोगः शास्त्रे दृश्यते। यथा उत्पवनादि संस्कार विशिष्ट आज्यम् अर्थः आज्य शब्दस्य शास्त्रे, तद्वत् केचन संस्काराः भवन्ति किल बर्हिषां सम्पादने, तादृश संस्कार विशिष्ट बर्हिः विशिष्टं बर्हिः एव अर्थः भवति बर्हिः शब्दस्य शास्त्रे इति मनसि निधाय वदति। अत्र बर्हिरादि शब्दानां शास्त्रे सर्वत्र संस्कृतेषु तृणादिषु प्रयोगात् तत्र पूर्व वृत्तान्तं प्रदर्शयति, पूर्वं यः सिद्धान्तः उक्तः तं प्रदर्शयति। पील्वादि शब्देषु शास्त्रीय रूढ़ि प्राबल्यस्य उक्तत्वात्, भवता एव सिद्धान्तिना उक्तत्वात् यूप आहवनीयादि शब्दवत् संस्कारवाचिनः बर्हिरादि शब्दाः इत्युक्ते पश्यन्तु, यूप शब्दस्य केवलं काष्ठः कश्चन अर्थः वा अथवा तक्षणादि संस्कार विशिष्टः काष्ठः अर्थः वा, कः अर्थः स्वीकर्तव्यः? संस्कार विशिष्ट काष्ठ, तक्षण अंजनादि संस्कार विशिष्टः एव अर्थः यूप शब्दस्य। एवमेव आहवनीयः इति शब्दस्य केवल अग्निः अर्थः वा अथवा पवमान इष्ट्यादि सहितः अथवा संस्कार सहितः, संस्कारैः विशिष्टः अग्निः अर्थः वा, आहवनीय शब्दस्य अर्थः कः? संस्कार विशिष्टस्यैव अग्नेः आहवनीयः इति नाम भवति। तर्हि तत्र यथा भवता उच्यते तद्वदेव अत्रापि आज्यादि शब्दानां संस्कार विशिष्टा शब्दानां संस्कार विशिष्टः एव अर्थः भवति इति पूर्वक्षी कथयति। यूप आहवनीयादि शब्दवत् संस्कारवाचिनः बर्हिरादि शब्दाः इति चेत् मैवम् अन्वय व्यतिरेकाभ्यां जातिवाचित्वात् आज्यत्वम् अर्थः, आज्य शब्दस्य आज्यत्वं जातिः अर्थः, अनन्तरम् आक्षेपात् द्रव्यं लभ्यते। पूर्वमपि अस्माभिः चिन्तितं, जातिः अर्थः चेत् व्यक्तेः लाभः कथम् इति प्रश्नः आसीत्, तदानीम् आक्षेपात् इति उक्तं। तद्वदेव अत्रापि जातिः अर्थः, व्यक्तिलाभस्तु आक्षेपात् भवति इति स्वीकर्तव्यम्। अन्वय व्यतिरेकाभ्यां जातिवाचित्वात् यत्र यत्र बर्हिरादि शब्द प्रयोगः तत्र तत्र जातिः इति अस्याः व्याप्तेः लोके वेदे च नास्ति व्यभिचारः। अर्थात् पश्यन्तु, लोके अपि यत्र यत्र आज्यम् इत्युक्ते यत्र यत्र बर्हिरादि शब्द प्रयोगः वर्तते तत्र तत्र जातिः वर्तते, अर्थः इति लोके वेदे च अर्थः गृह्यते। पश्यन्तु, बर्हि शब्दस्य लोके बर्हिष्त्व विशिष्ट पदार्थ बर्हिष्त्वम् अर्थः, जातिः अर्थः इति स्वीक्रियते चेत् वेदेपि तथैव भवितुम् अर्हति। वेदे तन्नास्ति, केवलं संस्कारः एव अस्ति इति न। अभिप्रायः गृह्यते वा? पश्यन्तु, आज्य शब्दस्य लोके अर्थः कश्चन उच्यते किल, तत्र आज्यत्वं धर्मः भवति, भवति न वा? वर्तते। वेदे आज्यमिति शब्दप्रयोगः क्रियते, तत्र आज्यत्वम् अस्ति न वा? अस्ति अस्ति एव, अस्ति। यद्यपि संस्कारोऽपि तत्र वर्तते उत्पवनादि, अथापि आज्यत्वं नास्ति इति न, तदस्ति एव, अर्थः गृहीतः किल। तदेव अत्र व्याप्तिरूपेण प्रदर्शयति। पश्यन्तु,
यत्र यत्र बर्हिरादि शब्द प्रयोगः तत्र तत्र जातिः इति अस्याः व्याप्तेः लोके वेदे च नास्ति व्यभिचारः। अर्थात लोके आज्यत्व विशिष्ट द्रव्यम आज्य शब्दस्य अर्थः लोके तो आज्यत्वं नास्ति आज्ये इति न वैपरीत्यं कुत्रापि न दृश्यते। संस्कार व्याप्तेस्तु लौकिक प्रयोगे व्यभिचारः दृश्यते। पश्यन्तु, यदि संस्कारः अर्थः इति चिन्तयतु, आज्य शब्दस्य संस्कारम् अर्थः उत्पवनादिः अर्थः इति चिन्तयतु, तस्य व्यभिचारः क्वचित् दृश्यते न वा इति प्रश्नः। किं वदन्ति भवन्तः? प्रश्नः गृहीतः वा? पुनः एकवारं पृच्छामि वा? एकवारं किं लोकव्यवहारतः व्यभिचारं सम्यक् उक्तं, सम्यक् उक्तं, सम्यक् उक्तं। पुनः प्रश्नं पृच्छामि, उत्तरं तु तेन उक्तं, सम्यक् उक्तं। पुनः प्रश्नं पृच्छामि। पश्यन्तु, आज्य शब्दस्य आज्यत्वम् अर्थः गृह्यते चेत् तत् लोकेऽपि भवति वेदेऽपि भवति, व्यभिचारः नास्ति। आज्य शब्दस्य यदि संस्कारः अर्थः उत्पवनादि तर्हि क्वचित् तद् वर्तते क्वचित् नास्ति इति वक्तुं शक्यते न वा इति प्रश्नः। शक्यते। लोकत्र सुलभं। लोके किं नास्ति? संस्कारः नास्ति। तर्हि संस्कारः व्यभिचर्यते, क्वचित् अस्ति क्वचित् नास्ति। तर्हि यः व्यभिचरितः भवति सः न अर्थः भवितुमर्हति। सम्यक् अभिप्रायः गृहीतः किल अधुना? तर्हि यः वरददेशिकं भवन्तः किमपि पृच्छन्ति वा? नास्ति, गृहीतः इति। गृहीतः इति, सम्यक्। तर्हि पश्यन्तु, यः अव्यभिचारी भवति अर्थः स एव ग्राह्यः, तदेव वदति। संस्कार व्याप्तेस्तु लौकिक प्रयोगे व्यभिचारः दृश्यते। क्वचित् देश विशेषे लौकिक व्यवहारः जातिमात्रम् उपजीव्य विना संस्कारं ते शब्दाः प्रयुज्यन्ते लोके। लोके सर्वत्र संस्कार विशिष्टस्यैव आज्यस्य व्यवहारः क्रियते वा शब्देन चेत् न। संस्कार रहितमपि आज्य शब्देन उच्यते। कथं पश्यन्तु, बर्हिरादाय गावः गताः इत्युक्ते बर्हि शब्दस्य उदाहरणं प्रदर्श्यते। क्वचित् बर्हिषः स्थापिताः, तत्र गावः आगत्य तत् स्वीकृत्य गच्छन्ति, तदानीम् एतादृश व्यवहारः भवति। बर्हिरादाय गावः गताः इति, तत्र किं बर्हि शब्दः संस्कार विशिष्टं पदार्थमेव बोधयति वा? न, यत्किंचित् पदार्थः बर्हिः पदार्थः तत्र वर्तते, तमादाय गच्छति इत्येव अर्थः। एवं क्रय्यम् आज्यम्, आपणे किञ्चित् विक्रयणार्थं स्थापितं वर्तते आज्यम्, इदं क्रय्यम् आज्यम् इत्युच्यते। तादृशस्थले तद् आज्यं किम् उत्पवनादि विशिष्टं वर्तते वा? नास्ति। तर्हि संस्कार अविशिष्टमपि आज्यं तत्र आज्य शब्दस्य अर्थः भवति इति कृत्वा एतादृशस्थले संस्कारः न अर्थः इति गम्यते। एवमेव पुरोडाशेन मे माता प्रहेळकं ददाति। प्रहेळकम् इत्युक्ते मधुरपदार्थः कश्चन, तावदेव। पुरोडाशेन निर्माय किञ्चित् स्वीट् ददाति माता इत्यर्थः। तर्हि एतादृशस्थले किम् अवगम्यते? संस्कारः न अर्थः इत्यवगम्यते। सः व्यभिचरति संस्कारः, तर्हि सः अर्थः न भवति। तस्मात् जातिवाचिनः एते शब्दाः इति उच्यते। बर्हिराज्य पुरोडाश शब्दाः संस्कारवाचिनः जात्यर्थाः वा इति संशयः प्रदर्श्यते। तदनन्तरं पूर्वपक्षः, शास्त्ररूढेः शास्त्रे तादृश प्रयोगः वर्तते संस्कार विशिष्टे
पदार्थे एतेषां शब्दानां प्रयोगः वर्तते इति कृत्वा ते संस्कारवाचिनः स्युः, संस्कारवाचकाः एव इति पूर्वपक्षः। जातिं त्यक्त्वा न संस्कारे प्रयुक्ता, जातिं त्यक्त्वा संस्कारे न प्रयुक्ताः लोकवेदयोः उभयत्र पश्यामश्चेत् जातिं त्यक्त्वा व्यवहारः कुत्रापि नास्ति, परन्तु संस्कारं त्यक्त्वा प्रयोगः वर्तते। तदेव वदति जातिं त्यक्त्वा न संस्कारमात्रे प्रयोगः वर्तते लोकवेदयोः। तत्रैव पश्यन्तु, संस्कारं त्यक्त्वा तु प्रयोगः वर्तते इति वदति। संस्कृतिं विनापि संस्कृतिं लोके दृष्टत्वात् जातिवाचिनः एते शब्दाः इति भाटमतानुसारेण अधिकरणरचना। अस्य विचारस्य प्रयोजनं किम् इत्युक्ते बर्हिषा यूपावटम् अवस्तृणाति इत्यत्र विना संस्कारेण स्तरणसिद्धिः। पश्यन्तु, बर्हिषा यूप अवटः इत्युच्यते, इत्युक्ते रन्ध्रं भवति किल, तत्र अवटः इत्युच्यते। तत्र बर्हिषां स्थापनम् उपस्तरणं कर्तव्यम्, उपरि गर्ते स्थापनीयं भवति। तत्र यदि बर्हिः शब्दस्य संस्कारः एव अर्थः तर्हि तत्र संस्कारविशिष्टस्यैव तत्र स्थापनं भवेत्, परन्तु तथा नास्ति। यत्किञ्चित् आदाय स्थापयितुं शक्यते इति एतादृश विचारस्य उपयोगः वर्तते, प्रयोजनं वर्तते। बर्हिषा यूपावटम् अवस्तृणाति इत्यत्र विना संस्कारेण स्तरणसिद्धिः। अत्रैव गुरुमतम् आह। बर्हिरादौ निमित्तस्य दुर्वचत्वान्नमेति चेत् जातेस्तत्र निमित्तत्वात् तद्युक्ता चोदना प्रमा। एतेषां मतानुसारेण अप्रामाण्यमुच्यते अस्य शब्दस्य। कुतः? बर्हिरादि शब्दानां प्रवृत्तिनिमित्तं किमपि नास्ति, अर्थात् जातिः अर्थः न इत्युक्तम् इति कृत्वा दुर्वचत्वात् निमित्तस्य एतेषां शब्दानाम् अप्रामाण्यम् इति चेत् न जातेः तत्र निमित्तत्वात्। प्रवृत्तिनिमित्तं किं भवति इत्युक्ते जातिः एव। जातेः तत्र निमित्तत्वात् तद्युक्ता चोदना। तद्युक्ता इत्युक्ते प्रामाण्यं युक्ता भवति, प्रमाणता युक्ता भवति चोदनायाः। चोदना प्रमा, तद्युक्ता चोदना प्रमा एव भवति। तद्युक्ता इत्युक्ते जातिविशिष्टा, अर्थात् जातिविशिष्टा इत्युक्ते जातिः तत्र निमित्तं भवति इत्यर्थः। इति कृत्वा तद्, अथवा एवमपि वक्तुं शक्यते युक्ता, जातिः तत्र प्रवृत्तिनिमित्तम् इत्यादिकं किमपि मास्तु। तद्युक्ता चोदना प्रमा, चोदना प्रमा युक्ता, समञ्जसं भवति इत्यर्थः, युक्तं भवति इत्यर्थः। चोदना प्रमा युक्ता भवति इति कृत्वा अप्रामाण्यशङ्का अत्र न भवति इति गुरुमतानुसारेण इदम् अधिकरणं निरूपितम्। अत्र समापयामः। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः।